फलताम्बूलादिकं निवेद्यानन्तरमाचमनीयं समर्प्य योपां पुष्पं वेद प्रजावान् पशवान् भवति चन्द्रमापां पुष्पं पुष्पवान् प्रजावान् पशवान् भवति यदेवं वेद योपामायतनं वेद आयतनवान् भवति यो वेदादोऽसुरः प्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रगतिलीलस्य परस्य महेश्वरः त्र्यम्बिकात्मेन उषतीश्वरशिवादन महावेदोक्तमन्त्र पुष्पाञ्जलिं समर्पयामि चतुर्वेदप्रिया चतुर्वेदमवतारत ओम अग्निमीले पुरोहितमन्यस्य धर्मवृत्तिजं होदारं कदातामं हरिः ओम विषयत्वर्धेत्वा बाल्यवतो बाल्यवत्तदेववत्सविता प्रार्पणदुश्रेष्ठतमाले कर्मणे हरिः ओम अग्नाजाहि वितलेकनानाव्यदातले विनोदा सत्यपरिषि हरिः ओम तन्नो देवीर्वट्टयापावहन्तवीतले सय्यारमिश्रमन्तनः तादृपूर्णमासव्या